कर्मकर्तृविदेशः कर्तृकर्मविदेशः कर्मकर्तृविदेशः कर्मकर्तव्योपदेशात् संशयः। कर्मकर्तृविदेश अग्रे अस्य भाष्यं संचरणं पठामि। भाष्यं भवता भाष्यं पठितं शिवार्गमणि दीपिका वा एतावता मया तु भाष्यमेव पठितं संचरणः तत्र अस्य किं शम्येव अग्रे सम्पूर्णं भाष्यं पठितम् अस्य सम्पूर्णं अगत स ब्रह्मा सशिवः सेन्द्रः सोऽक्षरः परमस्वराट् इति अनेन मन्त्रेणापि सब्रह्मा सशिवः सहरिः स्वातन्त्र्येण तत्र यद् वैष्णवादिभ्यः केवलं विष्णुरेव ब्रह्मा इति प्रतिपाद्यते तन्न यतोहि शिवः परमेश्वरस्य हृदये वर्तते अत एव तत्र विश्वात्मकत्वं पतित्वं नो चेत् विश्वपतित्वं शिवस्यैव सर्वत्र प्रसिद्धम् विष्णोः विश्वाधारत्वं प्रसिद्धं व्यापकत्वं प्रसिद्धं किन्तु विश्वपतित्वं विष्णोः न भवति भवति वा क्वचित् पुराणे इतिहासादौ विश्वपतित्वम् उल्लिखितं विष्णुविषये तत्रैवं समन्वीयते यतो नारायणस्य हृदये शिवः तस्य पतित्वम् अत एव नारायणस्य विश्वपतित्वं भङ्ग्या भवति एव अतो नारायण एव विश्वपतिः परब्रह्मभूतो जीवान्तर्यामित्वेन उपास्य इति तदात्मकत्वेन तदधिकत्वं तदुपास्यं च तद् उपास्यत्वं च परमेश्वरस्य वक्तुम् अयुक्तम् इति चेत् ये पूर्वपक्षः इत्यत आह कर्मकर्तृ व्यपदेशात् च इदानीं शिवार्कमुनि दीपिका पठ्यते अस्य इतः पठ्यताम् उपरि यदि भाष्यं मनसि निधाय एव शिवार्कमुनि दीपिका परिशील्यते एकैकस्य पदस्य तत्र वर्तते व्याख्यानम् इतः पठ्यताम् नारायणानाम् अभ्यासेन अच्युतानन्द हरिनामनिर्देशेन समुद्रशयित्वलिङ्गेन च अवगमितस्य तत्परत्वस्य अविचलत्वात् तस्माद्देवतान्तरेषु विश्वपतित्वादिश्रवणं परिचिन्न कतिपयैश्वर्यादि परतया योजनीयम् तत्र नारायण व्यतिरिक्तेषु विश्वपतित्वं तत् केवलम् औपचारिक गौणरीत्या एव सिद्ध्यति अत एव लौगाक्षिगीयसूत्रे कृच्छ्राङ्गहोममन्त्रः तदधीतं कृच्छ्राङ्गहोममन्त्रे तत्र एकादश मन्त्रैः अग्निसोमवायुसूर्येन्द्र यम वरुण कुबेर महासेन रुद्र ब्रह्मणां पृथिवी नक्षत्र अंतरिक्ष इत्यादीनाम् आधिपत्यम् उक्त्वा विष्णवे सर्वाधिपतये स्वाहा तत्र सर्वाधिपत्यम् अत्र विष्णोः यदुक्तं तेन विष्णोरेव सर्वाधिपत्यम् अर्थात् विश्वपतित्वं पतित्वं सिद्ध्यति किन्तु अत्र ये सिद्धान्तिना एवं प्रत्याक्षिप्यते अस्मिन् मन्त्रे एतेषां विश्व इत्यनेन एतेषां दशानाम् एकादशानां ग्रहणं भवति यदि विश्वपतित्वं विष्णोरेव स्यात् ब्रह्मणे तु ब्रह्मण लोकाधिपतित्वम् और अन्येषामपि तत् पृथ्वी नक्षत्र अंतरिक्षादीनां पतित्वं तत् तस्य उल्लेखः न भवति न स्यात् विष्णोरेव सर्वाधिपते स्वाहा इत्येव मन्त्रस्य तात्पर्यं स्यात् यतो हि ब्रह्मणे लोकाधिपते इति उक्त्वा तदनन्तरं स्वाहा इत्यन्तर अन्त स्वाहा इति अन्तैः एकादशविरमन्त्रैः अग्निसोमादीनां विश्व तत्तत् पृथिवी नक्षत्रान्तरिक्षादीनां पतित्वम् उक्त्वा तदनन्तरं विष्णवे सर्वाधिपतये स्वाहा इति तत्र एकस्तु प्रसङ्गस्य समाधानम् एकः भवति विष्णोः सर्वेषामेव सर्वान्तर्यामित्वात् सर्वभूतान्तरात्मत्वात् यतो हि विष्णुः एतेषां सर्वेषां सर्वभूतान्तरात्मा अतएव येषामपि पतित्वं येषां यस्य कस्यापि पतित्वं तस्यापि आपाततः पतित्वं विष्णुरेव भवति इति अपि वैष्णवादीनां
वैष्णवैः एवं प्रतिपादयितुं शक्यते। अत्र अयं सिद्धान्तः इदानीं सिद्धान्तः पठ्यतां। नारायणस्यात्मभूतः परमेश्वर एव। जी। नारायणस्य आत्मभूतः परमेश्वर एव विश्वपतित्वादि धर्मशाली न तो मूर्त्यात्मा नारायणः। स तु तदभेदभावनाभ्यासदार्ढ्येन तदभेदम् आपन्नः तद्धर्मैः व्यपदिश्यते न स्वकीयैः। तत्र विश्वपतित्वादि अनुपपत्तेः रुद्राध्याये हि परमेश्वरस्य प्रपञ्चान्तर्गतैक एकैकवस्त्वाधिपत्यप्रदर्शनेन सर्वाधिपत्यं स्थिरीक्रियते। तस्य न तावन्नमस्कारयोगेन दौर्बल्यं तद्योगे हि नमस्कार्य महिमसमर्पकाणां विशेषणानाम् अर्थविवक्षाम् एव उपोद्बलयति नत्वर्थविवक्षां वारयति। वारय स्पष्टं भोगेनि वेद्येन विशेषणानाम् अर्थविवक्षाम् उपोदबलयति उपब्रह्मयति तस्य तत् समर्थ्यते न तु अर्थविवक्षां वारयति। अर्थविवक्षायाः तद्योगो नमस्कार्य महिमा समर्पकाणां। नमस्कार महिमा समर्पकं को वर्तते? रुद्राध्याय। जी। सर्वाय सर्वशर्वाय नमस्ते अस्तु रुद्ररूपाय। तत्र सर्वपदं तत्र आगच्छति। सर्वात्म्यं सर्वाधिपत्यं सर्वपतित्वं विश्वपतित्वं। जी। एभ्यः किञ्चित् भिन्नतया व्याख्यातं। पत्युरसामञ्जस्यात् तत्र अग्रे यस्य पतित्वम् इति प्रसङ्गः। यतोहि टीकाकारः तत्र भाष्यकारः पाशुपतमतम् अनुसृत्य भाष्यं प्रणीतवान्। तस्यैव ब्रह्मणं क्रियते अप्पय्यदीक्षितेन। अप्पय्यदीक्षितः स्वतः तु अद्वैतम् इच्छति। तत्र यत्र यः प्रसङ्गः स एव अनुसर्तव्यः इति कृत्वा अप्पय्यदीक्षितेन श्रीगण्डभाष्यम् एव तावत् अत्र समर्थितम्। अस्मिन् भाष्ये यत्र किं भवति उपोद्बलकत्वेन नमस्कार्य उत्कर्षः तस्य न तावद् नमस्कारयोगेन दौर्बल्यम्। सर्वाधिपत्ये नमस्कारः परमेश्वरस्य प्रपञ्चान्तर्गत एकैकवस्त्वाधिपत्यप्रदर्शनेन सर्वाधिपत्यं स्थिरीक्रियते। सर्वाधिपत्यं तत्र सर्वाधिपत्यम् एव स्यात्। सर्वरूपाय नमः, नमः सर्वाय शर्वाय शर्वाय सर्वाय सर्वपदमपि केचित् साखीयेषु अभ्यस्यते। तो नमः हिरण्यवाहवे सेनानी दिशांच पतये नमो नमो इत्यादिभिः हरिकेशाय षष्पिञ्जराय त्रिकीमते पथीनां पतये नमः। तत्र सर्वस्मिन् किञ्चित् किञ्चित् तत्र परिकल्प्य तेषाम् आधिपत्यं पृथक्तया रुद्रप्रश्ने कथं नमस्क्रियते तत्र ब्रवीति अप्पय्यदीक्षितः। अनेन नमस्कारेण विशेषणानाम् अर्थविवक्षाम् एव उपोद्बलयति न तु अर्थविवक्षां वारयति। नमस्कारेण नमस्कारयोगेन सर्वाधिपत्यं सर्वपतित्व इति पक्षः न दुर्बलायते। सर्वपतित्वपक्षे दौर्बल्यं नैव आयाति। तथा च रुद्राध्यायगतेन अग्रे पठ्यताम्। जी। तथा च रुद्राध्यायगतेन अनितरसाधारणेन नमस्कारभूयस्त्वेन नमस्कार्यस्य सर्वोत्कर्षसिद्ध्य नमस्कारघटित तत्तन्मन्त्रगत नमस्कार्यविशेषणं समर्पित सर्वाधिपत्यादिरूप एव सिद्ध्यति। प्रार्थनायाः स्तुतिलिङ्गेन दौर्बल्यं भवदपि यत्र मन्त्रे सादृश्यते तत्रैव भवेत् न अन्यत्रापि। अन्यथा पुरुषसूक्त
पुरुष सूक्तैक वाक्यतापन्न उत्तर नारायणावसान गतेन प्रार्थनालिंगेन सूक्तद्वयस्यापि स्तुतिपरत्वं प्रसज्यते। तस्माद् रुद्राध्यायेऽपि येषु येषु मन्त्रेषु प्रार्थना दृश्यते तद्गतप्रार्थनीयविशेषणानां स्तावत् स्तावकत्वकल्पनेऽपि नान्यत्र तत्कल्पनावकाशः। तथापि नारायणम् उद्दिश्य विधान ऐदं पर्येण प्रवृत्तं वाक्यं नमस्कार वाक्येभ्यः तादर्थेन विश्वपतित्वादि समर्पकेभ्यः प्रबलम् इति चेत् न पतिं विश्वस्य इत्यादिरपि तद्विधानैदं पर्यासिद्धेः। इदं पर्यायः तत्र न सिद्ध्यति। पतिं विश्वस्यात्मैश्वरगुं शाश्वतं शिवमच्युतं। तत्र शिवमपि वर्तते, अच्युतं भवति। वैष्णवादयः एकान्ततः शिवं रुद्रं वा व्यावृत्य विष्णुपरोऽयम् अर्थः एवमेव स्थापयन्ति। तो अत एव तेषाम् अत्र तु नास्ति कोऽपि विवादः। विष्णोस्तु हृदये शम्भुः, शम्भोस्तु शिवस्य हृदये हरिः। और शिवः भूत्वा यजेत् शम्भुं, शिवः भूत्वा यजेत् विष्णुं, विष्णुर्भूत्वा यजेत् शिवम्। तत्र न कापि विप्रतिपत्तिः। हिन्दुवैष्णवादिभ्यः केवलं शिव ब्रह्म विष्णुरेव अत्र प्रतिपाद्यः, तस्यैव विश्वपतित्वं। तत्र अस्य उपोद्वलकत्वेन या नारायणसूक्तस्य नारायणसूक्तम् अत्र उदाह्रियते। नारायणसूक्ते किं वर्तते? पतिं विश्वस्य, पतं विश्वस्यात्मेश्वरं शाश्वतं शिवम् अच्युतम्। तत्र शिवमपि आगतः, अच्युतम् इति पदम् आगतः। अतः श्रुतेः तस्मिन् तात्पर्यम्। अत्रापि का विरोधः नास्ति। यतोहि नारायणस्य हृदये तत्र केवलम् आधिक्यं मत्तेभ्यः, यस्य यस्य अन्तर्गते सति यस्य यद्विशेषणं भवति तस्य आधिक्यं भवति इत्येव अत्र मीमांस्यते। शिवस्य नारायणस्य हृदये सति एव नारायणस्य यदि विश्वपतित्वं, तर्हि अन्तरङ्गस्य शिवस्य, अत्र शिव इति पदेन सदाशिवः ऊहनीयः। ईषद्बहिर्मुखस्य नारायणस्य यदि विश्वपतित्वं भवति, तद् विश्वपतित्वम् अन्तर्भूतया अवस्थितस्य सदाशिवस्य विश्वपतित्वे सति एव भवति। एवं अस्य सदाशिवस्य शिवस्य वा आधिक्यं वर्तते इत्येव अत्र मीमांस्यते। अथवा अन्यथा भेदः नास्ति। एतेषां मते केवल एकान्ततः वैष्णवम् इच्छन्ति, तेषां मते केवलं विष्णोरेव विश्वपतित्वं भवति और रुद्र अन्येषां देवतानां विश्वपतित्वं न भवति। अग्रे पठ्यताम्। जी। द्वितीयान्तानां तद्विश्वम् उपजीवति इति श्रुतिकर्मकक्रिया पठामि समझणः। एवम् श्रुतिकर्मकक्रियान्वये सम्भवति द्वितीयार्थग्रहणयोगात्। अनन्तम् अव्ययं कविं समुद्रेन्तं विश्वसम्भुवम् इति द्वितीयान्तपदानां यशेनार्थसम्बन्ध इति न्यायेन प्रथमान्तपदेभ्यः प्राचीनया क्रियया अन्वयोपपत्तेः प्रथमान्तानां भिन्नवाक्यत्वोपपत्तेः सर्वत्र प्रथमार्थकल्पने बहुधा वाक्यभेदस्य आश्रयणीयत्वात् द्वितीयान्तेषु तदर्थात्यागे प्रथमान्तपदघटितमन्त्रयोरेव तदाश्रयेण लाघवात्। लाघवात्। ये मन्त्रः किं वर्तते? मन्त्रांशः। यत्र मन्त्रांशमात्रं अनन्तम् अव्ययं कविगुं समुद्रेन्तं विश्वशोभं सम्भुवं पद्मकोशप्रतीकाशं तद्विश्वमुज्जीवति। तत्र अनन्तं द्वितीयान्तम् अव्ययं कविं समुद्रेयन्तं विश्वशम्भुवं, तत्र सर्वत्र द्वितीयः
ये तदन्त ये द्वितीया विभक्त्या किं सूच्यते तदर्थ अत्यागे तस्य अर्थत्यागानन्तरं प्रथमान्तवद घटितमन्त्रयोरेव आश्रयेण अस्य द्वितीयान्तस्य लाघवम् स्तुतकर्मक्रियान्वये सम्भवति द्वितीयार्थप्रहाणा योगात् द्वितीयान्तानां तद्विष्णुपजीवति इत्यादि तद्विष्णुपजीवति अस्यैव अनन्तम् अव्ययं कविगन् द्वितीयान्तेन तद्विश्वम् उपजीवति इत्यनेन सम्बन्धः तद्विष्णुपजीवति प्रथमे पतिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं परं ब्रह्म ये प्रथमा श्रुति प्राचीन श्रुति प्राचीनया क्रियया अन्वयो उपपत्तेः अन्वयः भवति अतएव प्रथमान्तानां भिन्नवाक्यत्वोपपत्तेः सर्वत्र प्रथमार्थकल्पने बहुधा वाक्यविहिताश्रय अनीयत्वात् द्वितीयान्तेषु तदर्थाभावे प्रथमार्थघटितमन्त्रयोरेव तदाश्रयेण लाघवात् अपि च नगरे पठ्यते जी। अपि च श्वेताश्वतरोपनिषदि एको हि रुद्र इति मन्त्रे शिवव्यतिरिक्तस्य जगदीश्वरत्वं निषिध्यते। तस्य हि अयमर्थः एक एव रुद्रः न तत्र द्वितीयस्तिष्ठति। किं सर्वात्मना निषिध्यते न य इमान् लोकान् ईशत ईशनीभिः शक्तिभिः इष्टे तादृग्द्वितीयो निषिध्यत इति। श्वेताश्वतर एव यो देवानामिति मन्त्रे तस्य विश्वाधिकत्वं च श्रूयते। तद्विश्वपतित्वं लिङ्गम् तद्विश्वपतित्वलिङ्गं तदन्यस्य विश्वपतित्वे तस्य तदधिकत्वा सिद्धेः। यद्यपि अत्र प्रार्थनारूपं स्तुतिलिङ्गं दृश्यते तथापि अत्र यच्छब्दयोगेन अनूद्यमानस्य विश्वाधिकत्वस्य प्रापकप्रमाणसापेक्षत्वात् तत्रैव श्वेताश्वतरे श्रूयमाणं तमीश्वराणां परमं महेश्वरं तं देवतानां परमं च दैवतं पतिं पतीनां परमं परस्तात् विदामदेवादेशमीड्यम् नाम देवं भुवनेशमीढ्यं न तस्य कश्चित् पतिरस्ति लोके न चेशितात् नैव च तस्य। भुवनेश मीढ्यम् इति पदं समीचीनं मीडियम् इति वा समीचीनम् ईड इति अर्चाथ धातुः वर्तते रामसुलाई महाभाग भुवनेश मीडियम् मीडियम पे ईडस्तु संपदा अच्छा ढकारः तो नास्ति न इद्यम इद्यम पूज्यत्वम अशुद्धं मुद्रितम् हाँ जी प्रणन्ति संपदा नारायण न तस्य कश्चित् पतिरस्ति लोके न तस्य कश्चित् पतिरस्ति लोके न चेशिता नैव च तस्य लिङ्गं सकारणं इपादिको कारणाधिपादिको न चास्य चास्य कश्चित् जनितास्ति चाधिपः इत्यादिकम् जी शब्दतो शब्दतः अर्थतश्च तत्प्रापकं प्रमाणम् इति ततो निर्विवाद विश्वाधिकत्व सिद्धिः अनुसन्धेया। ननु अग्निर्वै देवानां वमो विष्णुः परमः तदन्तरेण सर्वा अन्या देवता इति बहुरुजः इत्थं ब्राह्मणे विष्णोः सर्वदेवतोत्कर्षः श्रूयत इति चेत् मा एवम् अग्नौ वैष्णवपुरोडाशार्थवादस्यास्य अग्निर्मुखं प्रथमो देवतानां यद् प्रथमो देवतानाम् अग्निरेतु प्रथमो देवतानाम् अग्निः सर्वा देवता अग्निमुखा वै देवाः राजानो वा हयितो देवतानां यदग्नि सोमौ इत्यादि श्रुतिभिर्यथा अग्निदेवतानां स्यादृतूनां कुसुमाकरः द्विपदां ब्राह्मणश्रेष्ठ इत्यादि स्मृतिभिः हुतासन पुरोगमा इत्यादि विष्णुपुराणादि लिंगैश्च अग्नेः उत्कर्ष प्रतीतेः सर्वदेवता न्यूनत्वा योगेन अग्निः अग्निरवम् इत्यंसे कश्चित् देवता विशेषान् अवमः न्यूनः अवरः वा इत्येव रामसुलाई महाभाग अवम न्यून एक प्रयोग नावमा दुम्नं पति कृष्णामने किवित् स्वरूपमेव संपदा समानमिति ते अर्थे वर्तते न्यूनाद नो चेदपि अर्थः सम्यक् न लगी
अग्निर्देवानाम् अवमः। तर्हि देवानाम् अवमः इति किमर्थः? नहीं, अग्रे अस्य द्वितीयं वर्तते, अस्य मन्त्रस्य उत्तरार्धे जी जी। अग्निः देवानाम् अवमः ननु विष्णवे सर्वाधिपतय अवमः रक्तः नाशं पद अवरक्षणार्थक धातुः नास्ति। अवमः यदु अग्रे एक वगतः जी, ओ पंडित जी, जी अग्निर्देवानाम् अवमः ये मन्त्रः क्व वर्तते? त्रैव अस्ति स्वामित्राणाः। समानं तु नास्ति, समानम् इति कृष्णात् ये समानत्वम् उतर तर्हि फिर न्यूनः एव पदः। अग्निमे तत्र जायान् इति लिखितं। हृदयात् अधिकम् अग्निः, अग्निम् अपेक्ष्य कश्चित् अन्यः देवता ततो अधिकः अच्छा, देवानां तो अवमः इति न्यूनमेव कृत्वा। एको वर्तते। एक कस्मिन् पङ्क्तिः उद्घाट्यते। शिवमणि एकदा सर्च कृता पार्थास्य, ममापि सम्यक् न ज्ञायते। अवमः ननि देख रहा हूँ जी। नावमः कृष्णात् इति न न्यूनः इत्यर्थः। न न्यूनः, समानेऽपि अर्थे और अधिकेऽपि अर्थे अवमः इति पदं प्रयोक्तुं शक्यते। जी पद अस्मिन् ये द्वितीया वृत्तिः भवति। पुरा गतसप्ताहे अस्माभिः अधीतम्। अधमः निन्दितः इत्येव अर्थः। निन्दितः प्रकल्प कुत्र वर्तते, कस्मिन् वर्तते तस्मात् आत्मानं इति अवमः। अवक्षणादौ जी जी एवमेव व्युत्पत्तिः अस्ति स्वामी। अच्छा, अवमः ये मन्त्रः क्व नानुमान न्यूनः इत्येव क्वचित् मया न्यूनः। देवानां तद् अन्यत्रापि क्वचित् ब्राह्मणारण्यकेषु वर्तते। अस्मत् क्षेत्रीयाः ब्राह्मणाः अग्निरुच्छिष्टं न सेवन्ते। तत्रापि कश्चित् अवमः इति प्रसङ्गः वर्तते। कनिष्ठः, अग्नेः कनिष्ठत्वात् ज्येष्ठेन कनिष्ठस्य उच्छिष्टं न सेव्यते। सर्वदेवता न्यूनत्वा योगेन अग्निः अवम इत्यंसे कश्चित् देवता विशेषात् प्रति अग्नेः अवमत्वपरतया संकुचितार्थत्वस्य असदालम्बनार्थवादरूपत्वस्य वादत्वरूपस्य वक्तव्यतया तत्समभिव्याहृते विष्णुः परमम् इत्यंसेऽपि तथा तस्य उचितत्वात्। यत्तु इमम् अर्थवादम् अवलम्ब्य ग्रहणार्थं च पूर्वम् इष्टेः तदर्थत्वाद् इति जै जै पूर्वतन्त्राधिकरणे सिद्धान्तवर्णनं तदविवक्षितार्थं किञ्चित् अर्थवादम् अवलम्ब्य प्रवृत्ते पूर्वपक्षे तथा भूतम् एव अर्थवादान्तरम् अवलम्ब्य तन्निराकरणार्थं हृदयवाचाम् अहृदया एव प्रतिवाचो भवन्ति इति न्यायेन प्रवृत्तं कृत्वा अचिन्तारूपम् इति तत्रैव अधिकरणे वक्तव्यम्। एतेन विश्वस्माद् इन्द्र उत्तरः न किरीन्द्रत्वदुत्तर इत्यादि मन्त्रेषु इन्द्रादीनामपि विश्वोत्तरत्वं दृश्यत इत्यपि शङ्का निरस्ता। अस्माभिः पठितं गतसप्ताहे ये पठितमासीत्, इतः पठ्यत अयमर्थः। एवं पूर्वपक्षसिद्धान्तप्रकारं सूत्रार्थं च शब्दगत्या अर्थगत्या च सहस्रशीर्षकां देवम् इति आरभ्य इत्यादिना नारायणात्मा परमेश्वरः श्रूयते इति समीचीनम् इत्यन्तेन सन्दर्भेण सङ्ग्रहेण इताग्रे पठ्यतम्। एताः अग्रे ये सर्वं राद्धान्तितं वर्तते। नारायणात्मा परमेश्वरः श्रूयत इति समीचीनम्। नारायणस्य आत्मा तदन्तर्यामी परमेश्वर इति अयुक्तम्। नारायण खलुवत्र परं ब्रह्म इति श्रूयते, अतः स एव अन्तर्यामी इति युक्तम्।
अग्रे पठ्यताम् ये पूर्वपक्षः चलति उपरितनसन्दर्भ उपरितन संदर्भ पर्यालोचनया अपि तथैव स्पष्टम् अवश्यते। तत्र हि उपासकस्य हृदयपुण्डरीकं प्रस्तुत्य तस्य मध्ये महान् इत्यादिना संतापयति स्वं ये इति सम्पूर्णं मन्त्रम् उपस्थितं स्यात् तर्हि सम्यक् अर्थः लगति। तस्य मध्ये महानग्निर्विश्वारचिरविश्वतो मुखः सोग्रभविभजन् तिष्ठन्नाहारम् अजरः कविः प्रियगूर्धमदशायि रश्मयस्तस्य सन्तताः सन्तापयति सन्देहम् आपादतलमस्तगः। इति देहस्वामी स्वामित्व देहलिंगावगमित्वम्। अग्रे पठ्यताम्। जीवात्मानम् अग्निशब्दलक्षितं तन्मध्यगतम् उक्त्वा तस्य मध्ये वह्निशिखा इत्यादिना तत्प्रभारूपान्तरहृदयचिच्छक्तिं हृदयपुण्डरीकम् हृदयपुण्डरीकम् उकुलावच्छेदकृतदीर्घभावेन दीपशिखाकारां तन्मध्यगतां तन्मध्ये तदन्तर्यामितया निर्दृश्यमानः परमात्मा प्रकृतो नारायण एव भवेत्। न च पद्मकोशप्रतीकाशम् इत्यादिना वर्ण्यमानं हृदयपुण्डरीकं न शब्दनिर्दिष्टस्य उपासकस्य किन्तु प्राक्शब्दसन्निधाशितस्य नारायणस्यैव। यथा हृदयस्य अग्नेरवद्यति इत्यत्र न हृदयपुण्डरीकं न अशब्दनिर्दिष्टस्य उपासकस्य। अशब्दनिर्दिष्ट तत्र अवचनेनैव अत्र उक्तं हृदयपुण्डरीकम् अशब्दनिर्दिष्टस्य उपासकस्य तत् हृदयपुण्डरीकं न भवति। अग्रेपि तत्र एकमधिकरणं वर्तते सूत्रम् अर्भकौकत्वाधिकरणम्। तो तत् अर्भकौकत्वात् जनानां मुष्टिपरिमितं हृदयाकाशं भवति। तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानगी तत्सर्वं मुष्टिमात्रपरिमिते हृदये तस्य अभ्यन्तरे हृदयाकाशे तत्सर्वं कथं समावेष्टुं शक्यते। तत् मतान्तरे तत् कस्य निर्दिष्टस्य अशब्दनिर्दिष्टस्य उपासकस्य तद् हृदयपुण्डरीकं न भवति, किन्तु प्राक् शब्द सन्निधापितस्य नारायणस्य एव भवति। तो ये अस्मदादीनां जीवादीनां हृदयपुण्डरीके सर्वं न प्रतिष्ठितं, तस्मिन् सर्वं प्रतिष्ठितं स ब्रह्म स शिवः स हरिः इति नारायणस्य हृदयपुण्डरीकविषयम् एतत् वर्तते इति पूर्वपक्षः। किन्तु जी किन्तु पठामि समझना। किन्तु पूर्वानुवाके यः परः स महेश्वर इति प्रस्तुतः शिव एव इति वाच्यम्। प्राक् परं ब्रह्म परं ज्योति परमात्मेति प्रतिपादितस्य नारायणस्य उपासकत्वेन अन्वयः उपासकत्वेन अन्वया योगात्। तत्र नारायणस्य उपास्योपासक केचन तत्र आत्मानमेवावीत यद्वा आत्मन्येवात्मानमनुपश्येत। कः कं पश्येत? तत्र नारायणः तत् यथा सूक्ते उत्तरनारायणसूक्तस्य भवति साध्यनारायण ऋषिः सिद्धनारायणः देवता। तो स्वयं नारायणस्य एव उपासकत्व कल्पना यत् प्रतिपाद्यते तत् न समीचीनम्। उपास्य उपासकत्वेन अन्वया अयोगात्। अतः अन्वयायोगात् अतः य एषोक्षिणी पुरुषो दृश्यत इत्यत्र उपासकाक्षिवत् उपासकहृदयम् उपासनास्थानत्वेन निर्दिश्यते। तन्मध्यवर्ती परमात्मा च अव्यवहितप्रकृतो नारायणः न तु व्यवहितप्रकृतः शिव इति युक्तम्। आत्मा नारायणः पर इति नारायणस्यैव प्राक् परमात्मत्वेन उक्तत्वात् उपास्य परमात्मविभूतिषु स ब्रह्मा च शिवस्येन्द्र इति शिवस्य परिगणनाच्च ननु प्राग् उपास्यत्वेन निर्दिष्टस्य उपासनास्थानवर्तित्वप्रतिपादनम् उचितम्। शिव एव च तस्मिन् यदन्तस्तदुपासितव्यम् तदुपासितव्यम् इति पूर्वानुवाकविहितायाम् उपासनायां
उपास्यत्वेन निर्दिष्टः। तत्र उपास्य परस्य यत्पदस्य पूर्वापरमन्त्रगत रुद्र महेश्वर नाम समर्पित शिव पर्यवसायित्वात् एवं सहस्रशीर्षा देवम् इत्यारभ्य शीर्षं ऋक्परिशिष्टे महानारायणीये शीर्षं वर्तते। जी जी ये अस्माकं पुरुषसूक्तसंस्कारेण सहस्रशीर्षा इति एव सर्वो जनः ब्रवीति। तत्र सहस्रशीर्षं देवम् इत्येव पठनीयम्। जी पांचन सहस्रशीर्षं देवम् इत्यारभ्य नारायण गुण कीर्तन वैयर्थ्य परिहाराय तदुपासन विधेः कल्पनीयत्वेन तस्यापि उपास्यत्वेन प्रकृतत्वात् एतेन पद्मकोश प्रतिकाशम इत्यादेः पूर्वानुवाक विहित शिवोपासना संबंधी हृदय पुंडरीक संस्पर्शात् तदेश तद अपेक्षित गुण विधि परत्व सवशी परत्व अवशीयत इत्यपि शंका निरस्ता। नारायण गुण कीर्तन कल्प्य अत्र स्पष्टं नास्ति संचरण। नारायण गुणकीर्तन कल्प तदुपासन विधिना कल्पवत् नारायण गुणकीर्तन कल्प तत्र मतान्तरे नारायणस्य गुणकीर्तनं भवति। अच्छा वदा भागवते द्वितीयस्कन्धे स्मर्यते शाब्दस्य हि ब्रह्मण एष पन्था यन्नामभिर्ध्यायति धीरपार्थ। एतानि अनुसन्धातुं शक्यते। स्वामिचरणः भागवतस्य शाब्दस्य हि ब्रह्मण एष पन्थः जी जी शब्दस्य ब्रह्मणे से पंथा यन्नामभिर्ध्यायति धीरपार्थैः अपार्थै अपार्थै निष्फलै जी जी अग्रे एका पंक्ति न स्फुरति तस्मात् प्राप्त विद्वान् नाम ब्रह्मण एष पंथा यन्नामभिर्ध्यायति धीरपार्थैः परिभ्रमत् तत्र न पिण्डतीर्थान् मायामयी वासनया शया। वासनया शयानः। तस्माद् विद्वान् नामसु यावदर्थः स्यादप्रमत्तः व्यवसाय बुद्धि। अग्रिमः श्लोकः वर्तते। एवं पुराधारणात्मयोनिर्नष्टां स्मृतिं प्रत्यवरुध्य तुष्टा तथा ससर्जे दममोघ यथाप्यर्यात् प्राग् व्यवसाय बुद्धिः। यथा ते प्राग् व्यवसाय विद्वान् नामसु यावदर्थो स्यादप्रमत्तः व्यवसाय बुद्धि एवं कश्चित् पाठभेदः वर्तते। जी तत्र नाम अत्र अग्रे भविष्यति नाम कीर्तनपक्षः एकः वर्तते। नारायणस्य नामोल्लेखः। द्वितीयः भवति अतः कविर्नामसु यावदर्थः यादपतः कविर्नामसु यावदर्थः स्यादप्रमत्तः व्यवसाय बुद्धिः। जी हाँ, सिद्धेन्यथार्थे नयते तत्र परिश्रमं तत्र समीक्षण। समीक्षमाण सिद्धे अन्यथापि यत् सिद्ध्यति तत्र किमर्थं यत्नं करणीयं। सिद्धेन्यथार्थे नयतेत तावत् किं परिश्रमं सिद्धेन्यथार्थे नयते तत्र परिश्रमं तत्र समीक्षण। प्रमाणं यत् केवलं ध्यानेनैव परमेश्वरस्य उपास्तौ ये उपासनया एव सर्वं सिद्ध्यति। तो अपार्थैः ध्यानैः अपार्थैः नामभिः वाचां किं वाचां विज्ञापनकं हि तत् इति लिखितम्। तो अत्र केवलं नाम संकीर्तनम् अत्र न निषिध्यते। नाम संकीर्तनस्य अत्र निषेधः नास्ति किन्तु नाम संकीर्तनस्य एव निषेधः भवति। ये केवलं नाम संकीर्तनमात्रे पर्यवसिताः और तेन भगवतः यत् पारमार्थिकं और स्वरूपं पारमार्थिकं स्वरूपं शास्त्रादि विधौ ये निश्चेतुं न शक्नुवन्ति तेषाम् अत्र परिश्रमः। एतेन पदमकोशप्रदा किमत् नामभिः उपासनायाम् उपास्यत्वेन निर्दिष्टः। नारायणस्यैव प्राक्परमात्मत्वं
परमात्मत्वेन उक्तत्वात् उपास्य परमात्मा विभूतिषु सब्रह्मा स शिवः इति शिवस्यापि परिगणना भवति। विष्णुसहस्रनामसु शिवः वर्तते, शिवस्थाणुः रामो विरामो विरजो मार्गो एकः शिवः स्थाणुः इत्यपि वर्तते। जी जी। भूतादिर्निधिरव्ययः तत्र शिवः भूतादिनिधिरव्ययः शिवसहस्रनामेऽपि विष्णोरविधानानि सन्ति, बहूनि सन्ति। शिवसहस्रनामे नामसु विष्णो नारायणस्यापि अविधानानि सन्ति। अत्र अनेन न च जुह्वादीनाम् अव्यभिचरित हृदयस्य अव्यभिचरित शिवोपासना संबंधोऽस्ति। नारायण गुणकीर्तन कल्पवत् उपासना विधिना शिवोपासना प्रकरणस्य विच्छिन्नत्वात् न च जुहुवादीनाम् अव्यभिचारित संबंधवत् हृदयस्य अव्यभिचारित शिवोपासना संबंधो अस्ति। यथा जुहु इत्यादीनाम् अव्यभिचरित कृत संबंध अधास्य पर्णमयी जुहु भवति न स पापं शृणोति। तत्र व्यभिचरित कृत संबंध तद्वत् अस्य अव्यभिचरित शिवोपासना संबंधः अत्र नास्ति। येन प्रकरणाभावेपि जुहुवादिद्वारेण पर्णतादीनां क्रतुवन्वयवत् हृदयद्वारेण तद्धर्माणां वाक्यद्वारेण तदन्वयो भवेत्। उपासना संबंध एव हृदयस्य नाव्यभिचारितः। पर्णमयी जुहु इत्यादिवत् हृदये पद्मकोशपतिकाशं हृदयं चाप्यधोमुखम् इत्यादि अत्र कृतवन्वयवत् हृदयद्वारेण तद्धर्माणां वाक्यद्वारेण अन्वयः तद्वत् न भवति, न अव्यभिचरितः। उपासना संबंध एव हि हृदयस्य न अव्यभिचरितः लोकचिन्तादि साधारण्यात्। ये लौकिक चिन्तादि साधारण्यात् इति युक्ते ईश्वरः सर्वजना जानाति पर ईश्वरः सर्वभूतानां किं वर्तते हृद्देशेऽर्जुन तिष्ठति। तिष्ठति भ्रामयन् सर्वभूतानि चेतारूढानि। तो लोकरूढ्या अपि शास्त्रतः स्मृत्यादिभिः अपि परमेश्वरस्य हृदये निवासः प्रसिद्धः। तो लोकचिन्तादि साधारण्यात् अत्र उपासना संबंध एव हि हृदयस्य न अव्यभिचरितः। अत एव शुक्रं प्रविध्य हृदयं प्रविध्य इत्यादि मंत्राणां हृदयद्वारेण न विद्याङ्गतम्। अग्रे अग्रे पठ्यताम्। अद्य एनं सम्पूर्णं समाप्यताम्। जी। एतत् बहु दीर्घं वर्तते। कर्मत्वम् इति विद्याङ्गत्वाभावः एतावता स्थापितं हृदयद्वारेण। तस्मात् नारायणगुणकीर्तन सामर्थ्यकल्प्य इति अस्य अग्रे पठ्यताम्। जी। कर्मत्ता य एषु क्षिणी इत्यत्र इतः स्वांचरण नारायण गुणकीर्तन सामर्थ्य कल्प्य उपास्यत्वेन प्रकृतः स एव उपासक हृदय पुंडरीक मध्यगत जीवान्तर्यामित्वेन प्रतिपाद्य उपास्य शिवस्य तदन्तर्यामित्वं तदुपास्यत्वं च वक्तुम् अयुक्तम् इत्येव आशंका निराकरणार्थमिदं सूत्रम् इति कर्म करते व्यपदेशात् देशाय। तो अंतर्वादिना नारायण गुण कीर्तन सामर्थ्येन एव कल्प्य उपासनत्वेन गुण कीर्तनं नाम तत्र भवति
अस्माकं पक्षे तु योगिपक्षे भवति तज्जपस्तदर्थभावनम्। तो गुणकीर्तनं भवति भगवतः नाम रूपलीला नाम धाम श्रृंगार इत्यादीनां निरूपणं वर्णनं किरीटकेयूरमहर्हनिष्कैकी मण्युत्तमालङ्कृत सर्वगात्रं नारायणं केशवमभ्युपैमि। तत्र एवं भूतं नारायणं अस्य भवति कीर्तनं नाम नामभिरमां प्रकीर्तये। तत्र कीर्तनं नामपूर्वकं भवति तस्य वै पीड्यमानं वा नामभिरमां प्रकीर्तयेत् महाभारते लिखितं। तत्र नाम संकीर्तनं नामकीर्तनं यत् भवतः भवति तस्य उपासना उपास्यत्वेन तस्य नाम संकीर्तन सामर्थ्य कल्प्य उपासनोपास्यत्वेन प्रकृतस्य उपास्यो उपासक उपासक भावः भवति नाम संकीर्तन। यः नाम संकीर्तनं करोति तस्य तावत् भगवतः एव रूपत्वं मन्यते। तो प्रकृतः स एव उपासकः यः नाम कीर्तनादिभिः ईश्वरम् आरिराधिशति ईश्वरस्य प्रसादनम् इच्छति स एव उपासकः हृदयपुण्डरीकमध्यगत जीव अन्तर्यामित्वेन प्रतिपाद्य उपास्यः स एव जीवः उपास्यः इति शिवस्य तदन्तर्यामित्वं शिवस्य अन्तर्यामित्वम् और उपास्यत्वं च वक्तुम् अयुक्तं। यथा पूर्वं प्रोक्तम् अनेन तस्मिन् यदन्तस्तदुपासितव्यो। तत्र अग्निः देवानाम् अवमः इत्यादि अत्रापि उपास्यत्वं यद् प्रोक्तं तद् अयुक्तम्। उपासनायां नाम संकीर्तनम् उपासनायाम् अन्तर्भूतं न वा? वैष्णवग्रन्थाः भवता अधीताः रामचन्द्रशर्ममहाभागाः। आचार्य नाम संकीर्तनम तो उपासनायां प्राथम्येन नामोपासनयो जपमन्त्रः पृथक् भवति संकीर्तनमन्त्रः पृथक् भवति। अन्य नारायणस्य अत्र नारायण इति अस्मिन् महानारायणीये यत् सिद्धान्तिना नारायणस्य अन्तर्यामित्वेन नारायणस्यापि अन्तरत्वात् शिवस्य पतित्वं यत् प्रोक्तम् और तेन हेतुकेन नारायणस्यापि पतित्वं भवति इति उक्तं। तत्र ये वैष्णवादयः प्रत्यवस्थिता तेभ्यः नारायणगुणसङ्कीर्तन सामर्थ्य कल्प्य उपासना उपास्यत्वेन प्रकृतः स एव उपासकहृदयः हृदयपुण्डरीकमध्ये जीवान्तर्यामित्वेन प्रतिपाद्य उपास्य। अत एव शिवस्य तदन्तर्यामित्वं तदुपास्यत्वं च वक्तुम् अयुक्तम् इति वाक्ना आशङ्कितम्। अस्य निराकरणाय कर्मकर्तृव्यपदेशः इति अग्रे प्रोक्तम्। येषु भाषाग्रन्थेषु जो उमासहित ये जपदपुरारी इत्येव लिखितम्। एवं शिवस्यैव नारायणस्य उपास्यत्वं वर्तते। तत्र शिवस्य नारायणस्यापि शिवस्य आराधकत्वं शिवस्य तत्र रामेश्वरादिप्रसङ्गे पालुकालिङ्गं पिरवाय तस्य अभिषेकादिकप्रसिद्धम्। तो स्कन्दोपनिषदरीत्या तु अस्य सुष्ठु समन्वयः जायते। शिवस्य हृदये विष्णु विष्णोस्य हृदये शिवः शिवः भूत्वा यजेति विष्णु विष्णुर्भूत्वा यजेति। यदा शिवः यदानीम् उपास्यः तदानीं विष्णुर्भवति उपासकः। इदानीं विष्णुरुपास्यः तदानीं शिवः भवति उपास्यः। एवम् उपास्योपासकभावे भावस्य उभयोः तत्र किम् अविनाभावात् यदा हरिहरयोः अन्तर्भावविवेक्षया तत्र कष्टपि तत्र विवादः न भवति। अयमेव सिद्धान्तः आचार्य हरिहराद् वैदात्मिका शाश्वती भक्ति स्यात् इति भगवत्पादेन तत्र गंगा स्तोत्रे अंतमे उक्तम्। तस्य वक्तुम् अयुक्तम् इत्येवम् आशङ्का निराकरणार्थं शिवस्य अन्तर्यामित्वं शिवस्य उपास्यत्वं वक्तुम् अयुक्तम् इत्येवम् आशङ्का निराकरणार्थम् अग्रिमं सूत्रं प्रवृत्तं कर्मकर्तरि व्यपदेशात् च। अस्मिन् चकारः नास्ति, कर्मकर्तृव्यपदेशात् इत्येव वर्तते। चकारः वा नहि, मूले कर्मकर्तृव्यपदेशात् चकारः नास्ति। भोवि भट्टजी अद्य नागतः। जी स्वामी चरणार्पणं। नारायण।
देखो ये वो भी होती है ये मूलतः प्रवृत्तिपावकाश्रयम् मू- मूलतः प्रवृत्तिपावकाश्रयम् द्वादशान्तनिधनं शिवे जगत् द्वादशान्तनिधनं शिवे जगत् वाहतत्प्रथनयोर्निषेदुषि वाहदत्प्रथनयोर्निषेधुषे मज्जयस्व तव धाम निचित्परे। मञ्चयस्तु तव धाम निचित्पदे। अत्र प्रार्थ्यते यत् मूलाधारम् आरभ्य पावकाश्रयं तत्र चित्शक्ति चिदग्निर्भवति चिदग्निकुण्डनिलया इति नाम आगच्छति न वा ललितासहस्रनाम मूलाधारम् आरभ्य द्वादशान्तपर्यन्तानां जन्माग्रमूलकन्दना विरदय कंठतालु भूमध्य ललाट ब्रह्मरंध्र शक्ति व्यापिनी और व्यापिनी समनी उन्मिनी पर्यन्तानां द्वादशान्ते षण्ढस्वरान् वर्जयित्वा तत्र द्वादशान्त इति रिरि लिरि लिरि इति विहाय द्वादशस्वराणां येषु स्थानेषु चक्रेषु अवस्थितिर्भवति। द्वादशान्ते अह तत्र विसर्गे सम्पूर्णं चराचरं जगत् प्रबिलीयते। वाह तत्प्रथनयोर्निषेधुषि तत्र तत्र प्राणवाह वृत्तीनां वाह अत्र वाह इति पदस्य कश्चित् भिन्न एव अर्थः कृतं व्याख्यात्रिणा। वाह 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 भवति प्राणशक्ति वाह प्राणप्रपञ्चस्य वाह वाह प्रवहनशीलत्वात् प्राणानां वाह वाह प्रधनं यत्र भवति तस्मिंश्चित् पदे मां मज्जयस्व तत्र अर्भगवत् यथा माता अबोधम् अर्भगं क्रोडे अङ्के स्थापयित्वा एकस्मात् स्थानात् स्थानान्तरं नयति एवं मां योगिनं यतो स्वयं हि अहं चित्शक्तिविधुरः किमपि श्वसितुमपि न शक्नोमि। कुंडलिनी विश्व प्रपंच गृहीतां कुंडलिनी मूलम् आरभ्य द्वादशांत पर्यन्तं कथं नेतुं शक्नो। माता अत्र प्रार्थ्यते सा स्वयमेव तत्तत् जननांगना विकण्ठ तालु हृद कंठतालु ललाट भ्रूमध्य ललाट इत्यादि स्थानेषु उपरि उपरि मां नीत्वा और स्वचित पदे मां मज्जयस्व। घोषबदो गिरिवर्तते सनियतम योगम बिना सिद्धितम उसे अर्थांतर उहे योगम बिना अष्टांग योग षडंग योगम बिनापि योगस्य सिद्धयः केवलं भक्तिमात्रम् अवलंब्य तत्र चित्शक्त्यात्मिकायाः भगवत्याः शक्तिमाता भक्तिमात्रेणैव योगिना तत्सर्वं सम्पादयितुं शक्यते। उक्तं च महर्षि पतञ्जलिना आसन्नः तीव्रसंवेगानाम् आसन्नः। अथ इदानीं चिदाकाशं परमाकाशं वा प्राप्य जगद्विकल्पजालं विनाश्य संसारवासनयाः निःशेषं निवृत्तो भवति साधक इति वर्णयित्वा कस्यचिदाकाशप्राप्त्यधिकार इति वर्णनं कस्यचित् सर्वेषां तन्न भवति यस्योपरि भगवति भगवती यम् अनुगृह्णाति सद्वञ्जसैव तेन न ज्ञायते कथम् अहं मूलाधारात् द्वादशान्तपर्यन्तं वृत्तिः जीवत्वेन कथं नीता ये एकं ये साम्प्रदायिकं रहस्यं वर्तते गुरुणा एव तत्र निगमयितुं शक्यते। कुण्डलीजागरणस्य पूर्वं हृदये हंसरूपेण स्थितः जीवः अधः नीयते। मणिपुरे स्वादिष्ठाने मूलाधारे जीवः कुण्डलिन्या
कुण्डलिन्या संयुज्यते। सा च कुण्डलिनी तत्र किं भवति, सुषुम्ना ब्रह्मनाड्याः द्वारं सम्मुखेन पिदधति। मूले अस्य लिङ्गस्य किं नाम भवति, मूले भवति लिङ्गस्य नाम मिलाद ऊपरी नहीं वो स्वयंभूलिङ्गस्य। स्वयंभू लिङ्गं सार्धत्रिवलया त्रिवलयं सार्धत्रिवलयाकारेण परिवेष्ट्य स्वमुखेन तां ब्रह्मनाडीं पिदधाति। तो तस्य नाड्याः द्वारे भवति कफ इत्यादीनाम् अतिरेकेण तत्र रोधः भवति। अत एव हठयोनिनः प्रच्छदनविधारणाभ्यां यदवा कश्चित् प्राणायामविशेषम् अवलम्ब्य कुण्डलिनीं सुषुम्नां नाड्यां प्रावेशयति। तत्र लिखति अस्य हठयोगप्रदीपिका टीकाकारः, दण्डाहत इवोरगी, यथा दण्डेन आहता उरगी यथा व्युत्तिष्ठति एवमेव कुण्डलिनी उत्थिता भवति। किन्तु अत्र भक्त्यातिशयितया तत्र कुण्डलिनी एव योगी पीठानां निरूपणावसरे श्रीमद्देवी भागवते योगीनां मूलाधारे कुण्डलिनी रूपेण भगवती निवसति। तां स्तुत्वा भक्त्यातिरेकेण सा एव कुण्डलिनी तत्र शिशुं चक्रात् चक्रं नीत्वा स्वचित्पदे प्रविलापयति, स्वचित्पदे स्थापयति। अथ इदानीं चिदाकाशं परमाकाशं वा प्राप्य जगद्विकल्पजालं विनाशित। परमाकाशे जगद्विकल्पजालं नावशिष्यते, संसारवासनया निःशेषं निवृत्तो भवति साधकः इति वर्णयित्वा कस्यचिदाकाशप्राप्त्यधिकारः केषाञ्चित् तद्भवति। मातृस्तुतिव्याजेन चिदाकाशं परिचारयितुं स्तौति। ये निरावरणयुक्तिशालिनः ये निरावरण युक्तिशालिनः तान् प्रतिस्फुरति तत्परः नवः तत्परं नवः। तान् प्रतिस्फुरति तत्परं नवः। यत्र मेयमिति मातृघस्मरे यत्र मेयमिति मातृघस्मरे वासनापि न जगद्विभेदगा। वासनापि न जगद्वेदगा। ये तत्परे नभे यत्र किमुक्तम् अत्र उपरि कस्मिन् आकाशे चित्पदे चिदाकाशे स्वच्चित्पदे चित्पदे तव धाम्नि मां मज्जयस्व यदुक्तं तत् चित्पदं क्व वर्तते, परमाकाशे वर्तते। स्थूलाकाशं विहाय सूक्ष्माकाशं विहाय चिदाकाशं विहाय परमाकाशे पंचमे परमाकाशे भवति भगवत्याः चित्पदं मां तत्र नय इति प्रार्थयति। ये निरावरणयुक्तिशालिनः ये तत्र कः प्राप्तुं शक्नोति, तत्र चिदाकाशे चिदगगनं कः प्राप्तुं शक्नोति। ये निरावरणयोगं योगे दीक्षिताः। सावरणं विहाय निरावरणे यस्य संक्रमः भवति तत् संक्रम कौशलं येषां ते निरावरणयुक्तिशालिनः तान् प्रति तत् परं नभः स्फुरति। ये तु भौतिकाः ते भूताकाशे परिमिताः। अपञ्चीकृत पंचभूते रताः सूक्ष्म प्रपञ्चे ते सूक्ष्माकाशे निरता सूक्ष्माकाशपर्यन्तम् एव तेषां गतिर्भवति। ये चित्ताकाशे निरोधादिषु ये प्रवृत्ताः ते चित्ताकाश परिमिताः। येभ्यः विपरतरात् चिदाकाशे चित्ताकाशात् अंतःकरण असंभिन्ने यत् चिन्मण्डले ये चिदाकाशतया चिद्गगने यत्र चिद्गगन चंद्रिका यत्र भगवती चिद्गगनस्थ चिद्गगन चंद्रे चंद्रस्य चंद्रिका रूपेण यत्र भगवती विराजमाना तस्मिन् आकाशे भवन्ति पराकाशे तद्भवति चिदाकाश। चिदाकाशात् अपि परतरं भवति परमाकाशः। ये पंचव्योमाम्बा शास्त्रेषु वर्णिताः। ये खेचरी बीजस्य पंच अवयवाः भवन्ति। हकारः सकारः खकारः हकारः रेफः और एकारः बिंदुरनुस्वारश्च। तत्र भवति व्योमगा व्योमेशी व्योमचारिणी व्योमगा
व्योमगा, व्योमेशी, व्योमस्था, व्योमचारिणी और चिदाभास व्योमांबा एवं पंच व्योमांबा भवन्ति। भगवती पंचधा स्वात्मानं विभज्य असौ शिशु मम साधकाः मम चित्पदं चित्पदे स्थातुमिच्छति इति कृत्वा स्वात्मानं पंचधा विभज्य शिशुं ततः मूलं जननाग्रम आरभ्य द्वादशान्तपर्यन्तं नयति और तत्र स्वचित्पदे स्थापयति और भगवत्या चित्पदे तत्र जगत् इत्यस्य नामधामन विद्यते। सर्वदा विश्वोत्तीर्ण अवस्थायां भगवती स्वभक्तं प्रभा तत्र मात्र मेयमिति मातृघसमरे अत्र स्थूलादि आकाशे किं भवति मातृणा मेयेन मेयः मितिना ग्रस्यते। मितिः प्रमितिः यत् भवति प्रमाणं तद्भवत् तत् मातरि प्रविलीयते। तो अत्र मात्र मेय इति त्रिसॄणाम् एकमुष्टम् एव ग्रासः क्रियते परमे व्योमनि भगवत्या चित् शक्तिरूपिण्या देव्याः। तो तत्र वासना अपि न जगद्विभेदः। जगद्विभेदः भिन्नवेद्य प्रथा यत्र भवति मायीयमलस्य सम्पर्कात् तादृशी वासना अपि तत्र नावशिष्यते। पंचदा भवति तथापि तदोत पंचकृत्यानि करोति। बीजावस्थापन प्रविलापन तत्स्थानं बीजावस्थापनं भवति यतः पुनः जगद्विभेदगा वासना उदेति। बीजरूपेण कारणावस्थायां तत्र विश्वप्रपञ्चं बडधान्यकणिकान्यायेन तत्र निवसति कारणावस्थायां। ततोपि परतरे यत्र मात्र मान मेय इति त्रिसॄणाम् एकमुष्टम् एव भगवत्याः कवलीकारः क्रियते। तत्र जगद्विभेदका तत्र जगतः भेद भिन्न वेद्य प्रथा हेतुभूता मायामलस्य सम्पर्काभावात् तत्र वासना अपि नावशिष्यते। श्रवणम्। जी ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद स्वात्मा परमार्थावभास। हम्म?